शनिः यः पोता स पुनातु मां पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यत् अग्ने क्रत्वा क्रतो गुम्रनु यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्या अन्देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सधमाद्येषु मयग्स्यामपतयोरयीनां वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेने शिरोमयो भूः या वा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनीतां बृहद्भिः सवितस्त्रिभिः वरिशिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहि मां येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः सम्भृतगं रसं सर्पगं सपूतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः सम्भृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान्त्समर्धयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीच्य यमो राजा प्रमृणाभिः पुनातु मा जातवेदा मोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। भद्रं दधातु ॐ शान्तिः शान्तिः शान्तिः। अथ वायोरेकादश पुरुषस्यैकादशस्त्रीकस्य प्रभ्राजमानानागं रुद्रानागस्थाने स्वतेजसा भानि व्यवदातानागं रुद्रानागस्थाने स्वतेजसा भानि वासिकि वैद्युतानागं रुद्रानागस्थाने स्वतेजसा भानि रजतानागं रुद्रानागस्थाने स्वतेजसा भानि परुषानागं रुद्रानागस्थाने स्वतेजसा भानि श्यामानागं रुद्रानागस्थाने स्वतेजसा भानि कपिलानागं रुद्रानागस्थाने स्वतेजसा भानि अतिलोहितानागं रुद्रानागस्थाने स्वतेजसा भानि ऊर्ध्वानागं रुद्रानागस्थाने स्वतेजसा भानि अवपतन्तानागं रुद्रानागस्थाने स्वतेजसा भानि वैद्युतानागं रुद्रानागस्थाने स्वतेजसा भानि प्रभ्राजमानीनागं रुद्राणीनागस्थाने स्वतेजसा भानि यवदातीनागं रुद्राणीनागस्थाने स्वतेजसा भानि वासुकि वैद्युतीनागं रुद्राणीनागस्थाने स्वतेजसा भानि रजतानागं रुद्राणीनागस्थाने स्वतेजसा भानि परुषानागं रुद्राणीनागस्थाने स्वतेजसा भानि श्यामानागं रुद्राणीनागस्थाने स्वतेजसा भानि कपिलानागं रुद्राणीनागस्थाने स्वतेजसा भानि अतिलोहितीनागं रुद्राणीनागस्थाने स्वतेजसा भानि ऊर्ध्वानागं रुद्राणीनागस्थाने स्वतेजसा भानि
अवपतन्ति नागं रुद्राणि नागस्थाने स्वतेजसा भानि वैद्युति नागं रुद्राणि नागस्थाने स्वतेजसा भानि ॐ भूर्भुवस्वः रूपाणि वो मिथुनं मानो मिथुनगं रेढ्वम् अथाग्नेरष्टपुरुषस्य अग्नेः पूर्वदिश्यस्य स्थाने स्वतेजसा भानि जातवेदस उपदिश्यस्य स्थाने स्वतेजसा भानि सहोजसो दक्षिणदिश्यस्य स्थाने स्वतेजसा भानि अजिरा प्रभव उपदिश्यस्य स्थाने स्वतेजसा भानि वैश्वानरस्यापरदिश्यस्य स्थाने स्वतेजसा भानि नर्यापस उपदिश्यस्य स्थाने स्वतेजसा भानि पङ्क्तिराधस उदग्दिश्यस्य स्थाने स्वतेजसा भानि विसर्पिन उपदिश्यस्य स्थाने स्वतेजसा भानि ॐ भूर्भुवस्वः दिशो वो मिथुनं मानो मिथुनगं रेढ्वम् दक्षिणपूर्वस्यां दिशि विसर्पि नरकः तस्मान्नः परिपाहि दक्षिणापरस्यां दिश्य विसर्पि नरकः तस्मान्नः परिपाहि उत्तरपूर्वस्यां दिशि विषादि नरकः तस्मान्नः परिपाहि उत्तरापरस्यां दिश्य विषादि नरकः तस्मान्नः परिपाहि आयस्मिन् सप्तवासवा इन्द्रियाणि शतक्रतविद्येते इन्द्रघोषावो पशुभिः पुरस्तादुपदधताम् मनोजवसो वः पितृभिर्दक्षिणत उपदधताम् प्रचेतावो रुद्रैः पश्चादुपदधताम् विश्वकर्माव आदित्यैरुत्तरत उपदधताम् त्वष्टावो रूपैरुपरिष्टादुपदधताम् संज्ञानं वः पश्चादिति आदित्यः सर्वोऽग्निः पृथिव्यां वायुरन्तरिक्षे सूर्यो दिवि एवाह्यग्ने एवाहि वायो एवाहि इन्द्र एवाहि पूषन् एवाहि देवाः आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्च स्करर्धिया वायुवश्वरश्मिपतयः मरीच्यात्मानो अद्रुहः देवीर्भुवनसूवरीः पुत्रवत्वाय मे सुता महानाम्नीर्महामानाः महसो महसस्वः देवीः पर्जन्यसूवरीः पुत्रवत्वाय मे सुता अपाश्न्युष्टिमपारक्षः अपाश्न्युष्टिमपारघम् अपाघ्रामपचावर्तिम् अपदेवीरितो हिता वज्रं देवीरजीतागश्च भुवनं देवसूवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशत भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागं शतधाहि समाहितासो सहस्रधायसं शिवा नश्यन्तमा भवन्तु दिव्या आप ओषधयः
वै पुष्करपर्णं सत्यगं रुक्मः अमृतं पुरुषः तस्यैतत् कूर्ममुपदधाति अपामेव मेधमवरुन्धे अथो स्वर्गस्य लोकस्य समष्ट्यै आपमापामपस्सत्त्वाः अथो आहुः सर्वेषु यज्ञक्रतुष्विति एतद्धस्म वा आहुः शण्डिलाः कमग्निञ्चिनुते सत्रियमग्निञ्चिन्वानः कमग्निञ्चिनुते सावित्रमग्निञ्चिन्वानः कमग्निञ्चिनुते नाचिके
युवेहं यमराजगान् शतमिन्नु शरदः अदो यद्ब्रह्मविलभम् पितॄणां च यमस्य च वरुणस्याश्विनो रग्नेः मरुतां च विहायसां कामप्रयवणं मे अस्तु सह्येवास्मि सनातनः इति नाको ब्रह्मिश्रवो रायोधनं पुत्रानापो देवीरिहाहिता इषीर्ष्णीं गृध्रशीर्ष्णीं च अपेतो निर्ऋतिगं हथः परिबाधग्श्वेतकुक्षं निजङ्घगं शबलोदरं सतान् वाच्यायया सह अग्नेनाशय सन्दृशः ईर्ष्यासूये बुभुक्षां मन्युं कृत्याञ्च दीधिरे तथेन किगुं शुकावता अग्नेनाशय सन्दृशः पर्जन्याय प्रगायत दिवस्पुत्राय मीढुषे स नो यवसमिच्छतु इदं वचः पर्जन्याय स्वराजे हृदो अस्त्वन्तरन्तद्युयोत मयो भूर्वातो विश्वकृष्टयः सन्त्वस्मे सुपिप्पला ओषधीर्देवगोपाः यो गर्भमोषधीनां गवां कृणोत्यर्पतां पर्जन्यः पुरुषीणां पुनर्मामयित्विन्द्रियं पुनरायुः पुनर्भगः पुनर्ब्राह्मणमयितुमात् पुनर्द्रविणमयितुमात् यन्मेद्यरेतः पृथिवीमस्कान् यदोष तस्मिन् नियमविशेषाः तृषवणमुदकोपस्पर्शी चतुर्थकालपानभक्तः स्यात् अहरहर्वा भैक्षमश्नीयात् औदुम्बरीभिः समिद्भिरग्निं परिचरेत्
पुनर्मामयित्विन्द्रियमित्येतेनानुवाकेन उद्धृतपरिपूताभिरद्भिः कार्यं कुर्वीत असञ्चयवान् अग्नये वायवे सूर्याय ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्यः ऋतुभ्यः संवत्सराय वरुणायारुणायेति व्रतहोमाः प्रवर्ग्यवदादेशः अरुणाः का अण्डऋषयः अरण्येऽधीयीरन् भद्रं कर्णेभिरिति द्वेजपित्वा महानाम्नीभिरुदकगुं सग्स्पर्श्य तमाचार्यो दद्यात् शिवानः शन्तमेत्योषधीरा लभते सुमृडीकेति भूमिम् एवमपवर्गे धेनुर्दक्षिणा कगुं संवासश्च क्षौमम् अन्यद्वा शुक्लम् यथा शक्ति वा एवग्स्वाध्यायधर्मेण अरण्ये धीयीत तपस्वी पुण्यो भवति तपस्वी पुण्यो भवति भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 तृतीयात् पुरुषात् सोमं न पिबति इन्द्राग्नि इति इन्द्र अग्नि एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति तौ एव अस्मै सोमपीठमिति सोमपीठं प्रेति यच्छतः उपेति एनं सोमपीठ इति सोमपीठः नमति यत् ऐन्द्रः भवति इन्द्रियं वै सोमपीठ इति सोमपीठः इन्द्रियम् एव सोमपीठमिति सोमपीठम् अवेति रुन्धे यत् आग्नेयः भवति आग्नेयः वै ब्राह्मणः स्वाम् एव देवताम् अनुसमिति तनोति पुनरुत्सृष्ट इति पुनः उत्सृष्टः भवति पुनरुत्सृष्ट इति पुनः उत्सृष्टः इव हि एतस्य सोमपीठ इति सोमपीठः समृद्ध्या इति समृद्ध्यै ब्राह्मणस्पत्यमिति ब्राह्मणः पत्यं तु परम् एति लभेत अभिचरन्नित्यभिचरन् ब्रह्मणः पतिम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति तस्मै एव एनम् एति वृष्यति ताजक आर्तिम् एति ऋच्छति तु परः भवति क्षुरपविरिति क्षुरपविः वै एषा लक्ष्मी यत् तु परः समृद्ध्या इति समृद्ध्यै स्भ्यः यूपः भवति वज्रः वै स्भ्यः वज्रम् एव अस्मै प्रेति हरति शरमयमिति शरमयम् बर्हिः शृणाति एव एनम् वैभीदकः युद्धः भिनत्ति एव एनम् बार्हस्पत्यं शितिपृष्ठमिति शितिपृष्ठम् एति लभेत ग्रामकाम इति ग्रामकामः यः कामयेत पृष्ठं समानानां स्याम् इति बृहस्पतिम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव एनम् पृष्ठं समानानां करोति ग्रामी एव भवति शितिपृष्ठ इति शितिपृष्ठः भवति बार्हस्पत्यः हि एषः देवतया समृद्ध्या इति समृद्ध्यै पौष्णं श्यामम् एति लभेत अन्नकाम इत्यन्नकामः अन्नं वै पूषा पूषणम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति
सः एव अस्मै अन्नं प्रेति यच्छति अन्नाद इत्यन्न अदः भवति श्यामः भवति एतत् वै अन्नस्य रूपं समृद्ध्य इति समृद्ध्यै मारुतं प्रश्निम् एति लभेत अन्नकाम इत्यन्न कामः अन्नं वै मरुतः मरुतः एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै सजातानिति सजातान् प्रेति यच्छति ग्रामे अन्नकाम इत्यन्न कामः अन्नं वै मरुतः मरुतः एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै अन्नं प्रेति यच्छन्ति अन्नाद इत्यन्न अदः एव भवति प्रश्निः भवति एतत् वै अन्नस्य रूपं समृद्ध्य इति समृद्ध्यै ऐन्द्रम् अरुणम् एति लभेत इन्द्रियकाम इति इन्द्रियकामः इन्द्रम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मिन् इन्द्रियं दधाति इन्द्रियावी एव भवति अरुणः भ्रूमानिति भ्रूमान् भवति एतत् वै इन्द्रस्य रूपं समृद्ध्या इति समृद्ध्यै सावित्रम् उपध्वस्तमित्युपध्वस्तम् एति लभेत सनिकाम इति सनिकामः सविता वै प्रसवानामिति प्रसवानाम् ईशे सवितारम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै सनिं प्रेति सुपति दानकामा इति दानकामाः अस्मै प्रजा इति प्राजाः भवन्ति उपध्वस्त इत्युपध्वस्तः भवति सावित्रः हि एषः देवतया समृद्ध्या इति समृद्ध्यै वैश्वदेवमिति वैश्वदेवं बहुरूपमिति बहुरूपम् एति लभेत अन्नकाम इत्यन्नकामः वैश्वदेवमिति वैश्वदेवं वै अन्नं विश्वान् एव देवान् स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै अन्नं प्रेति यच्छन्ति अन्नाद इत्यन्न अदः एव भवति बहुरूप इति बहुरूपः भवति बहुरूपमिति बहुरूपं हि अन्नं समृद्ध्या इति समृद्ध्यै वैश्वदेवमिति वैश्वदेवं बहुरूपमिति बहुरूपम् एति लभेत ग्रामकाम इति ग्रामकामः वैश्वदेव इति वैश्वदेवाः वै सजाता इति सजाताः विश्वान् एव देवान् स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै सजातानिति सजातान् प्रेति यच्छन्ति ग्रामी एव भवति बहुरूप इति बहुरूपः भवति बहुदेवत्य इति बहुदेवत्यः हि एषः समृद्ध्या इति समृद्ध्यै प्राजापत्यमिति प्राजापत्यं तु परम् एति लभेत यस्य अनाज्ञातमित्यनाज्ञातम् इव ज्योक् आमयेत् प्राजापत्य इति प्राजापत्यः वै पुरुषः प्रजापतिरिति प्रजापतिः खलु वै तस्य वेद यस्य अनाज्ञातमित्यनाज्ञातम् इव ज्योक् आमयति प्रजापतिमिति प्रजापतिम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव एनं तस्मात् श्रामात् मुञ्चति तु परः भवति प्राजापत्य इति प्राजापत्यः हि एषः देवतया समृद्ध्या इति समृद्ध्यै वषट्कार इति वषट्कारः वै गायत्र्यै शिरः अच्छिनत् तस्यै रसः परेति अपतत् तं बृहस्पतिः उपेति अगृह्णात् सा शितिपृष्ठेति शितिपृष्ठा वशा अभवत् यः द्वितीयः परापतदिति परा अपतत् तं मित्रावरुणाविति मित्रावरुणौ उपेति अगृह्णीता अंसा द्विरूपेति द्विरूपा वशा अभवत् यः तृतीयः परापतदिति परा अपतत् तं
विश्वे देवाः उपेति अगृह्णन् सा बहुरूपेति बहुरूपा वशा अभवत् यः चतुर्थः परापतदिति परा अपतत् सः पृथिवीं प्रेति अविशत् तं बृहस्पतिः अभीति अगृह्णात् अस्तु एव अयं भोगाय इति सः उक्षवश इत्युक्षवशः समिति अभवत् यः लोहितं परापतदिति परा अपतत् तत् रुद्रः उपेति अगृह्णात् सा रौद्री रोहिणी वशा अभवत् बार्हस्पत्यां शितिपृष्ठामिति शितिपृष्ठाम् एति लभेत ब्रह्मवर्चस काम इति ब्रह्मवर्चसा कामः बृहस्पतिम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसं दधाति ब्रह्मवर्चसीति ब्रह्मवर्चसी एव भवति छन्दसा वै एषः रसः यत् वशा रसः इव खलु वै ब्रह्मवर्चसमिति ब्रह्मवर्चसं छन्दसाम् एव रसेन रसं ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अवेति रुन्धे मैत्रा वरुणीमिति मैत्रा वरुणीं द्विरूपामिति द्विरूपाम् एति लभेत वृष्टिकाम इति वृष्टिकामः मैत्रं वै अहः वारुणी रात्रिः अहोरात्राभ्यामित्यहः रात्राभ्यां खलु वै पर्जन्यः वर्षति मित्रावरुणाविति मित्रावरुणौ एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति तौ एव अस्मै अहोरात्राभ्यामित्यहः रात्राभ्यां पर्जन्यं वर्षयतः छन्दसां वै एषः रसः यत् वशात् रसः इव खलु वै वृष्टिः छन्दसाम् एव रसेन रसं वृष्टिम् अवेति रुन्धे मैत्रा वरुणीमिति मैत्रा वरुणीं द्विरूपामिति द्विरूपाम् एति लभेत प्रजाकाम इति प्रजाकामः मैत्रं वै अहः वारुणी रात्रिः अहोरात्राभ्यामित्यहः रात्राभ्यां खलु वै प्रजा इति प्राजाः प्रेति जायन्ते मित्रावरुणाविति मित्रावरुणौ एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति तौ एव अस्मै अहोरात्राभ्यामित्यहः रात्राभ्यां प्रजामिति प्राजां प्रेति जनयतः छन्दसां वै एषः रसः यत् वशा रसः इव खलु वै प्रजेति प्राजान् छन्दसाम् एव रसेन रसं प्रजामिति प्राजाम् अवेति रुन्धे वैश्वदेवीमिति वैश्वदेवीम् बहुरूपामिति बहुरूपाम् एति लभेत अन्नकाम इत्यन्नकामः वैश्वदेवमिति वैश्वदेवं वै अन्नं विश्वान् एव देवान् स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै अन्नं प्रेति यच्छन्ति अन्नाद इत्यन्न अदः एव भवति छन्दसां वै एषः रसः यत् वशा रसः इव खलु वै अन्नं छन्दसाम् एव रसेन रसम् अन्नम् अवेति रुन्धे वैश्वदेवीमिति वैश्वदेवीम् बहुरूपामिति बहुरूपाम् एति लभेत ग्रामकाम इति ग्रामकामः वैश्वदेवा इति वैश्वदेवाः वै सजाता इति सजाताः विश्वान् एव देवान् स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै सजातानिति सजातान् प्रेति यच्छन्ति ग्रामी एव भवति छन्दसा वै एषः रसः यत् वशा रसः इव खलु वै सजाता इति सजाताः छन्दसाम् एव
उपेति धावति ज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपग्स्तपन्नभितपन् रोचनो रोचमानः शोभन शोभमानः कल्याणः रौद्रीं रोहिणीम् एति लभेत अभिचरन् नित्यभिचरन् रुद्रम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति तस्मै एव एनम् एति वृष्टति ताजक आर्तिम् एति ऋच्छति रोहिणी भवति रौद्री हि एषा देवतया समृद्ध्या इति समृद्ध्यै स्फ्यः यूपः भवति वज्रः वै स्फ्यः वज्रम् एव अस्मै प्रेतिहरति शरमयमिति शरमयम् बर्हिः श्लृणाति एव एनम् वैभीदकः इद्मः भिनत्ति एव एनम् असौ आदित्यः नावीति अरोचत तस्मै देवाः प्रायश्चित्तिम् ऐच्छन् तस्मै एतां सौरीं श्वेतां वशाम्
एति अलभन्ता त्वया एव अस्मिन् रुचम् अदधुः यः ब्रह्मवर्चसकाम इति ब्रह्मवर्चसा कामः स्यात् तस्मै एतां सौरीं श्वेतां वशाम् एति लभेत अमुम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसं दधाति ब्रह्मवर्चसीति ब्रह्मवर्चसी एव भवति वै लुवः यूपः भवति असौ वै आदित्यः यतः अजायत ततः बिल्वः उदिति अतिष्ठत् स योनीति सा योनि एव ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अवेति रुन्धे ब्राह्मणस्पत्यामिति ब्राह्मणः पत्याम् बभ्रुकर्णीमिति बभ्रुकर्णीम् एति लभेत अभिचरन्नित्यभिचरन् वारुणम् दशकपालमिति दशकपालम् पुरस्तात् निरिति वपेत् वरुणेन एव भ्रातृव्यम् ग्राहयित्वा ब्रह्मणा स्तृणुते बभ्रुकर्णीति बभ्रुकर्णी भवति एतत् वै ब्रह्मणः रूपम् समृद्ध्य इति समृद्ध्यै स्फ्यः यूपः भवति वज्रः वै स्फ्यः वज्रम् एव अस्मै प्रेतिहरति शरमयमिति शरामयम् बर्हिः शृणाति यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्त वै शीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुक्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ गोविन्द